नमः। ॐ सर्वलिंगाय नमः। ॐ शिवाय नमः। ॐ शिवलिंगाय नमः। ॐ ज्वलाय नमः। ॐ जललिंगाय नमः। ॐ आत्माय नमः। ॐ आत्मलिंगाय नमः। ॐ परमाय नमः। ॐ परमलिंगाय नमः। ॐ भवाय देवाय नमः। ॐ सर्वाय देवाय नमः। ईशानाय देवाय नमः। ॐ असुपते देवाय नमः। ॐ रुद्राय देवाय नमः। ॐ उग्राय देवाय नमः। ॐ भीमाय देवाय नमः। ॐ महतोर्देवाय नमः। ॐ भवस्य देवस्य पत्नी नमः। ॐ सर्वस्य देवस्य पत्नी नमः। ईशानस्य देवस्य पत्नी नमः। ॐ वसुपतेर्देवस्य पत्नी नमः। ॐ रुद्रस्य देवस्य पत्नी नमः। ॐ उग्रस्य देवस्य पत्नी नमः। ॐ भीमस्य देवस्य पत्नी नमः। ॐ महतोर्देवस्य पत्नी नमः। उग्ररामलिंगेश्वर स्वामिने नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नासि भवे भवस्ववान् भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। घोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु सर्वेभ्यः। पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो। श्री उग्ररामलिंगेश्वर स्वामिने नमः। नानाविविध दिव्य परिमल पत्र पुष्प पूजां समर्पयामि।